ॐ श्री परमात्मने नमः धा सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मया सक्तमनाभागम् युञ्जन्मदाश्रयः असंशयम् समग्रम् माम् यथा ज्ञास्यति तत् शृणु ज्ञानम् देऽहम् स विज्ञानम् इदम् वक्ष्याम्यशेषतः यज्ञात्वानेह भूयो यज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः खं अहंकार इति यं भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे जीवभूताम् महाबाहो धार्यते जगत। धार्यते जगत् एतद्योनी भूतानि सर्वाणीत्युपधारय अहम् कृष्णस्य जगतः प्रभवः प्रणयस्तथा मत्ता परतरम् नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदम् प्रोतम् सूत्रे मणिगणायिव रसोऽहमप्सु कौन्तेया प्रभास्मि शशिसूर्ययोः रणवा सर्व वेदेषु शब्दारखे पौरुषं ऋषो पुञ्जो गंधा प्रतीयां चा तेजस्स्यास्मि विभावसो जीवनं सर्वभूतेषु तपस्स्यास्मि तपस्वीशो बीजं सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्वी नामहं भरम बलवतां अहं कामरागविवर्जितम् धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजस्तानुये मत्त एवेति तान् विद्धि न त्वहम् तेषु ते मयि त्रिभिर्गुणमयै भावैः सर्वमिदम् जगत् मोहितम् नाभिजानाति मामेभ्यपरमव्ययम् दैवी ह्येषा गुणमयि मम माया दुरर्जया मामेव ये प्रपद्यन्ते मायामेताम् तरन्ति ते न माम् दुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः मायया बहुद्यानासुरम् भावमाश्रिताः चतुर्विधा भजन्ते माम् जनाः सुकृष्णोऽर्जुन आतो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षव येषाम् ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनो क्यर्थम् अहम् स च मम प्रियः उदाराः सर्व एवैते ज्ञानीत्वात्वैव मे मतम् आस्ति च स हि युक्तात्मा मामेवानुत्तमाम् गतिम् बहूनाम् जन्मनामन्ते ज्ञानवाना प्रपद्यते

स तया श्रद्धया युक्तः तस्याराधनमीहते लभते जतः कामान् हि तान् अन्तवर्तुफलम् तेषाम् तद्भवत्यल्पमेदसाम् देवान् देव यजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तम् व्यक्तिमापन्नम् मन्यन्ते मामबुद्धयः परम् भावमजानन्तो ममा व्ययमनुत्तमम् नाहंसः प्रकाशः सर्वस्यायोर माया समावृतः मूढोऽयम् नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तप येषाम् त्वन्त गतम् पापम् जनानाम् पुण्यकर्मणा ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते माम् दृढव्रताः जरामरण मोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदो कृष्णम अध्यात्मं कर्म चाखिलम् साधि बोधाधि दैवम् माम् साधि यज्ञं च ये विदु प्रयाण काले पि च माम् ते विदुर्युक्त चेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः